ईपीजी पाठशालायां भवतां भवतीनां च स्वागतम्। मम नाम रामराज उपाध्यायः श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य पौरोहित्यविभागे उपाचार्योऽस्मि। अथर्ववेदे कल्पसूत्राणि इति विषयम् अवलम्ब्य अहमत्र समुपस्थितोऽस्मि। अत्र वैतानश्रौतसूत्रस्य परिचयः, कौशिकगृह्यसूत्रस्य परिचयः, अन्ये श्रौतसूत्र गृह्यसूत्रादि भाष्यकाराणां परिचयः अत्र भविष्यति। अथर्ववेदस्य कल्पसूत्रेषु के विषयाः निर्धारिताः सन्ति, तेषां समेषाम् उपरि संकेतमात्रेण यथा समयेन अत्र व्याख्यानं भविष्यति। आदौ प्रस्तावना। कल्पो वेद विहितानां कर्मणाम् आनुपूर्वेण कल्पना शास्त्रम् इति कल्पसूत्रस्य परिभाषा प्राप्यते। कल्पसूत्रे तस्य वेदस्य यागविधयः प्रतिपादिताः सन्ति। अथर्ववेदस्य श्रौतसूत्रस्य नाम वैतानसूत्रम् अस्ति। केचन विद्वांसः अस्य नाम वितानकल्पः वदन्ति। कात्यायनश्रौतसूत्रस्य व्याख्याकाराः कर्काचार्यमहोदयाः वैतानसूत्रस्य स्मरणम् अथर्वसूत्रम् इति उक्त्वा कुर्वन्ति। अत्राथर्ववेदेन सह सम्बद्धानां चतस्रीणां कृतीनाम् अपि वर्णनं प्राप्यते। कौशिकसूत्रं, नक्षत्रकल्पः, शान्तिकल्पः, आङ्गिरसकल्पश्च। अत्र अथर्ववेदस्य कर्मकाण्डीयप्रक्रियाया अनुपालनार्थं विधिः वर्णितोऽस्ति। श्रौतयज्ञानां प्रतिपादनम् अथर्ववेदस्य माध्यमेन कथं कुर्यात् इति एतत् सर्वम् अथर्ववेदस्य श्रौतसूत्रे अर्थात् वैतानश्रौतसूत्रे प्रतिपादितम् अस्ति। अनेन प्रकारेण संस्काराणां प्रतिपादनं गृह्यसूत्रे भवति। अतः अथर्ववेदीयानां जनानां संस्काराणां सम्पादनार्थम् अथर्ववेदस्य गृह्यसूत्रस्य अध्ययनम् अतीवावश्यकम् अस्ति। अथर्ववेदस्य गृह्यसूत्रस्य नाम कौशिकगृह्यसूत्रम् अस्ति। कौशिकगृह्यसूत्रानुसारेण अथर्ववेदीया जनाः गृह्यसम्बन्धी कर्मणां प्रतिपादनं कुर्वन्ति। अथर्ववेदीयानां जनानां कृते तथा च सर्वेषां वैदिकानां कृते इदं ज्ञानं महत्त्वपूर्णं भविष्यति इति मे मतम्। वैतानश्रौतसूत्रस्य परिचयः। सर्वेषां श्रौतसूत्राणां कालः गृह्यसूत्रात् पूर्वं प्राप्यते, परञ्च वैतानश्रौतसूत्रस्य कालः कौशिकगृह्यसूत्रस्य अनन्तरं प्रतिभाति। अस्य श्रौतसूत्रस्याधारग्रन्थः प्रतीयते कौशिकगृह्यसूत्रम्। डॉक्टर कुन्दनलाल शर्मा महोदयाः स्वकीये ग्रन्थे कल्पसूत्रे लिखन्ति, वैतानश्रौतसूत्रस्य नाम सम्भवतः अस्य ग्रन्थस्य प्रथमसूत्रोपरि अस्ति। वैतानश्रौतसूत्रस्य प्रथमं सूत्रम् अस्ति अथ वितानस्य। अस्य ग्रन्थस्य कः कर्ता इत्यादि विषये अस्मिन् ग्रन्थे किञ्चिद् अपि न प्राप्यते। पुराकाले अस्य वेदस्य श्रौतसूत्रं न आसीत्। अन्येषां सर्वेषां वेदानां
आसीत्। अथर्ववेदस्यापि श्रौतसूत्रं भवेत् इति विचार्य सम्भवतः अनन्तरम् अथर्ववेदस्य श्रौतसूत्रस्य रचना अभवत्। इतोपि कारणं भवितुं शक्यते अथर्ववेदस्य प्रयोगः श्रौतयागे नासीदेतदर्थम् अस्य श्रौतसूत्रस्य आवश्यकता न आसीत्। अथर्ववेदस्य प्रयोगः तु गृह्यसंस्कारे अधिकम् अस्ति, एतदर्थं गृह्यसूत्रस्य निर्माणं प्रथमं जातम्। श्रौतसूत्रस्य निर्माणं तदनन्तरम् अभवत्। अथर्ववेदे श्रौतयागानां वर्णनं 20तमे काण्डे विद्यन्ते। अतः अस्य काण्डस्य आधारोपरि एव श्रौतसूत्रस्य रचना जाता। अस्मिन् वैतानश्रौतसूत्रे 8 अध्यायाः सन्ति। एते सर्वे अध्यायाः 43 कण्डिकासु विभक्ताः सन्ति। गार्वे महोदयानुसारेण श्रौतसूत्रस्य 14 अध्यायाः सन्ति, परञ्चान्तिमेषु 6 अध्यायेषु प्रायश्चित्तसूत्रं प्रतिपादितम् अस्ति। सम्भवतः उत्तरवर्तीकाले येषां 6 अध्यायानां समावेशः सञ्जातः इति सोमादित्यस्य आक्षेपानुविधिसंज्ञके भाष्ये सिद्धं भवति, यतो हि इदं भाष्यम् 8 अध्यायेषु सन्ति। वैतान श्रौतसूत्रस्य वर्णविषयाः। प्रथमे अध्याये परिभाषा दर्शपूर्णमासविधिः। द्वितीये अध्याये अग्न्याधेयः अग्निहोत्रम् आरम्भणीयेष्टि पुनराधेयः आग्रयणेष्टिः चातुर्मास्यः पशुबन्ध्यः वर्णिताः सन्ति। तृतीये अध्याये अग्निष्टोमः। चतुर्थे अध्याये उक्थ्यः षोडशी अतिरात्र वाजपेयः आप्तोर्यामः। पंचमे अध्याये अग्निचयनं सौत्रामणिः। षष्ठे अध्याये गवामयनं। सप्तमे अध्याये राजसूयः अश्वमेधः पुरुषमेधः सर्वमेधः। अष्टमे अध्याये एकाः अहीनश्च कामेष्ट्यश्च विषयाः सन्ति। वैतान श्रौतसूत्रस्य कौशिकगृह्यसूत्रेण सह सम्बन्धः। वैतान श्रौतसूत्रस्य कौशिकगृह्यसूत्रेण सह घनिष्ठं सम्बन्धं दृश्यते। उभयोः सूत्रयोः समानवाक्यांशानां शब्दानां च प्रयोगः संकेतयति सम्बन्धः। यथा वैतान श्रौतसूत्रे पितृपवीतः तथा च कौशिकगृह्यसूत्रे पितृपवीति प्रतिपादितम् अस्ति। रसप्राशनीशब्दः वैतान श्रौतसूत्रे कौशिकगृह्यसूत्रे च प्रतिपादितम् अस्ति। अनेन प्रकारेण नैके शब्दाः कल्पसूत्रनाम्नि ग्रन्थे लिखिताः सन्ति, येन प्रतिभाति उभयोः सूत्रयोः समानशब्दानां वाक्यांशानां च प्रयोगः सञ्जातः। वैतान श्रौतसूत्रस्य दर्शने एवं प्रतिभाति अत्र सर्वत्र कौशिकगृह्यसूत्रस्यावलम्बनम् अस्ति। वैतान श्रौतसूत्रस्य भूमिकायाम् 18 पृष्ठे वैतान श्रौतसूत्रस्य कौशिकगृह्यसूत्रस्य च रचना कौशिकेन अथवा तस्य वंशजैः अभवत् इति प्राप्यते। वैतान सूत्रस्य व्याख्याकाराः सोमादित्यस्य आक्षेपानुविधिभाष्ये कौशिकीये वैतानकल्पे लिखितम् अस्ति, येन वैतान श्रौतसूत्रं कौशिकीयां परम्परायाम् अस्ति इति
परंच काशिकर महोदयाः एवं न स्वीकुर्वन्ति। दुर्गामोहन भट्टाचार्यस्य मतम् अस्ति कौशिकगृह्यसूत्रं पृथक् अस्ति, वैतानस्रौतसूत्रं च पृथक् अस्ति। अनयोः ग्रन्थकारयोः अपि भिन्नता अस्ति, कालो अपि भिन्न अस्ति, अतः परीक्षणस्य आवश्यकता विद्यते। गोपथ ब्राह्मणेन सह वैतानस्रौतसूत्रस्य सम्बन्धः। गोपथ ब्राह्मणं वैतानस्रौतसूत्रात् परवर्ती अस्ति। गोपथ ब्राह्मणस्य नैकेषु स्थलेषु वैतानस्रौतसूत्रस्य संकेतः प्राप्यते। शतपथ ब्राह्मणस्य शैल्यां वैतानस्रौतसूत्रस्य मन्त्रान् अपि गोपथ ब्राह्मणम् उद्धृतं करोति। वैतानस्रौतसूत्रे अंगिरौषधीनां वर्णनं प्राप्यते, परञ्च अथर्वण्यौषधीनां संकेतः चित्यादिभिः आथर्वणीभिः इति पदेन अस्ति। अस्य पूर्णं विवृतं कौशिकगृह्यसूत्रे प्राप्यते। गोपथ ब्राह्मणस्य समक्षे उभे सूत्रे आस्तां विषयेऽस्मिन् कीथमहोदयानां मतं विद्यते। वैतानतः गोपथ ब्राह्मणं प्राचीनम् अस्ति। वैतानस्रौतसूत्रे ब्राह्मणोक्तम् उक्तम् इत्यादि शब्दानां प्रयोगः गोपथ ब्राह्मणं प्रति संसूचयति। कौशिकगृह्यसूत्रस्य परिचयः। अथर्ववेदस्य एकमेव गृह्यसूत्रम् अस्ति कौशिकगृह्यसूत्रम्। गृह्यसूत्रेषु गृह्यकर्मणां संस्कारादिविषयाणां प्रतिपादनं भवति, परञ्चास्मिन् गृह्यसूत्रे विवाहगर्भाधानमेधाजनन जातकर्मादिभिः सह श्रौताग्नीनाम् अध्वर्यप्रवृत्तिरित्विजाम् अग्निहोत्रादिश्रौतकर्मणां च प्रतिपादनम् अस्ति। अस्मिन् तन्त्रमन्त्रादिविषयाणां रोगनाशकोपायानाम् अभयकर्मणां युद्धे जयपराजयादीनां विविधानां विषयाणां सविस्तृतं वर्णनं प्राप्यते। वास्तविकरूपेण कौशिकगृह्यसूत्रम् आथर्वणक्रियाकलापानाम् आभिचारिककृत्यानां मन्त्रतन्त्रादीनां च विषयाणाम् अधिकं प्रतिपादनं करोति। गृह्यकर्मणि प्रतिपादनम् इदं सूत्रम् अपेक्षया अल्पं करोति। केशवकृतपद्धत्यानुसारेण इदं गृह्यसूत्रम् अथर्ववेदस्य चतस्रीणां शाखानां कर्मकाण्डस्य प्रतिपादनं करोति। अन्येषां गृह्यसूत्राणां परम्परानुसारेण उपजीव्यं स्वकीयं श्रौतसूत्रं भवति, परञ्च कौशिकं गृह्यसूत्रं स्वकीयस्य वैतानस्रौतसूत्रस्य उपजीव्यम् अस्ति। अस्य गृह्यसूत्रस्य रचना अपि वैतानस्रौतसूत्रस्य पूर्ववर्ती विद्यते। कौशिकगृह्यसूत्रम् अथर्वणपरम्परायाः पोषकः अस्ति। प्रत्यक्षरूपेण अथर्ववेदसंहिताया उपर्याधारितम् अस्ति इदं सूत्रम्। कौशिकगृह्यसूत्रस्य वर्ण्यविषयाः। कौशिकगृह्यसूत्रे 14 अध्यायाः सन्ति। सविषयकं विभाजनम् इत्थम् अस्ति। प्रथमोऽध्यायः पाकयज्ञस्य परिभाषा, दर्शपौर्णमासयज्ञः, शान्त्युदकञ्च। द्वितीयोऽध्यायः मेधाजननकर्म, ब्रह्मचर्यव्रतानां साफल्यतार्थं कर्माणि।
ग्राम्य संपदः सर्वसंपदः सामनस्य विषयक कर्माणि वर्चस्यानि सांग्रमिक कर्माणि पदच्युत राज्ञ पुनरागमनम मांडलिकानां राज्ञाभिषेकः परमेश्वराभिषेकश्च। तृतीयेऽध्याये निरतिनिवारकं कर्म चित्राकर्म समुद्रकर्म अष्टका हलचालनम वपन कर्म रसकर्म नवशाला निर्माणम यात्रा कर्म वृथोत्सर्ग विधि आग्रहायणीयेष्टि धनाद्यैश्वर्याणां प्राप्ति कर्म च। चतुर्थोऽध्यायः भैषज्यानि विविध रोगाणां प्रशान्तये मंत्रतंत्राणि च विषनाशनम स्त्रीकर्माणि संतानोत्पत्तिकर्म पुंसवन संस्कारः गर्भाधान संस्कारः सीमंतकर्म वशीकरणम सपत्नीजयकर्म स्वापनकर्म जायापत्योरक्रोधकरणकर्म दौर्भाग्यकरणम सौभाग्यकरणम ईर्ष्याविनाशनम मन्युविनाशन कर्म च। पंचमोऽध्यायः लाभालाभ जय सुख दुःखोत्कर्षापकर्ष सुभिक्ष दुर्भिक्ष क्षेम भय रोग आरोगाणां पूर्वज्ञानोपायः दुर्दिन विनाशनं कर्म विवादेषु विजयः पौरुषशक्तिवर्धनं वर्षाकरणार्थं कर्म अभिचार निवारणं नदी प्रवाह विधिः विविधेषु पदार्थेषु सौमनस्य स्थापनं विविधानि प्रायश्चित्तानि दुःस्वप्न दर्शने शांति कर्म पाप नक्षत्रेषु जनन शांति ज्येष्ठाग्रजस्य विवाह रहिते स्वविवाहस्य शांति आधाने दीक्षायां च शांति कर्म काकोपविष्ट दोष शांति शकुनादि शांति इत्यादि विषयाश्च। षष्ठोऽध्यायः अभिचार कर्माणि षडाभिचार कर्माणि सन्ति येषां नामानि मारण मोहन वस्य उच्चाटन स्तंभन विद्वेषणादीनि विद्यन्ते। सप्तमोऽध्यायः स्वस्तेनं कर्म मंगलात्मकानि कर्माणि व्याघ्रादिभिर्भयस्य मुक्तये उपायाः गवां कल्याणार्थम उपायाः पल्लीपत्तने ग्राम गृह शांति कर्माणि अग्निदावानलादीनां रक्षार्थोपायाः नावः जलप्लुतेन रक्षणाय कर्माणि नष्टप्राप्त्युपायाः आयुष्य कर्माणि स्थालीपाकः वर्चस्यानि गोदानं चूड़ाकरण संस्कारः उपनयन संस्कारः मेधाजनन संस्कारः नामकरण संस्कारः निर्णयनम अन्नप्राशनम काम्यकर्म च। अष्टमोऽध्यायः शवयज्ञानां विधयः। नवमोऽध्यायः गृहे अग्न्याधानं सायं प्रातर्हवनं बलिहरणम् आग्रयणं च। दशमोऽध्यायः विवाह संस्कारः। एकादशोऽध्यायः अंत्येष्टिकर्म पिंड पितृयज्ञः। द्वादशोऽध्यायः अतिथेरागमने मधुपरकादि स्वागत विधयश्च। त्रयोदशोऽध्यायः अद्भुत कर्माणि यथा भूमिचलनम् आदित्योपप्लवः मूर्तीनां नृत्यगायनं च गोः वत्सद्वय जनन शांति उपायाः आकाशफेन स्वरूपः उल्कापातनं सप्तर्षीणां समीपे धूमकेतुरागमनं। चतुर्दशोऽध्यायः आज्यतन्त्रम् अष्टकातन्त्रं वेदारम्भः इंद्रमहोत्सवः अनध्यायादि सर्वे विषयाः अत्र वर्णिताः सन्ति। चतुर्दशस्वध्यायेषु त्रयोदशतमोऽध्यायः शुभाशुभलक्षणां
शकुनादीनांच विषयानां वर्णनं करोति। अस्याध्यायस्य वैशिष्ट्यं स्वीयम् अस्ति। प्रतीकरूपेण पठिताः मन्त्राः सर्वेषां दुर्लक्षणानां प्रभावान् विनष्टं कुर्वन्ति। कौशिकसूत्रस्य अथर्ववेदेन सह सम्बन्धः। कौशिकगृह्यसूत्रस्य अध्ययनेन एवं सिद्ध्यति अथर्ववेदस्य सम्बन्धः शौनकीयशाखया अस्ति। कौशिकगृह्यसूत्रे चतुरध्यायिकायाः प्रगृह्यसम्बन्धी नियमानां ज्ञानम् अस्ति। स्वकीये सूत्रे बहुषु स्थलेषु चतुरध्यायिकामनुस्मरणं करोति। यथा परं मृत्यो इति, मारिषाम इन्दो इति च। केवलम् एवमेव नहि अपितु परम्परागत संहिता पाठे भाषा त्रुटीन् अपि तदवत् स्वीकृतमस्ति। यथा वाङ्म आस्यन् इति, आसन् इति, अव्यसश्चेति, अव्यचसश्च इति। कौशिकगृह्यसूत्रस्य वैशिष्ट्यम् अस्ति प्रसिद्धान् मन्त्रान् प्रतीकरूपेण वर्णनम्। अवशिष्टाः सर्वे सकलपाठे लिखिताः सन्ति। संहितानां व्याप्तानां सूक्तमन्त्राणां प्रयोगः प्रसङ्गानुसारेण यथास्थानं विनियुक्तम् अस्ति। यथा अथर्ववेदस्य मन्त्राणां निरूपणं विविधेषु विषयेषु क्रियन्ते। कौशिकगृह्यसूत्रे गण्डमालाव्याधिविनाशनाय मन्त्रद्वयानां विनियोगः प्राप्यन्ते। अथर्ववेदस्य एकस्याया एव ऋचः विविधाः विनियोगाः प्राप्यन्ते। यथा प्रतिग्रहदोषस्य प्रशान्तये प्रतिग्राह्यवस्तुनः अभिमन्त्रणं, पाकयज्ञे नित्यनैमित्तिककाम्यकर्मणां न्यूनातिरिक्तदोषप्रशमनाय अनुमन्त्रणं, ब्रह्मचारी वटोः दण्डस्य छिन्ने अपरस्य दण्डस्याभिन्नमन्त्रणादयश्च। अथर्ववेदस्य अग्निदेवताको मन्त्रः दुरात्मादि जनितानाम् अपनोदनार्थं कृतम् अस्ति। आज्यस्य परमेष्ठिन् जातवेदस्तन्विषन्, अग्ने तौलस्य प्रासान् यातु धानान् विलापय। मन्त्रस्यावबोधने कौशिकगृह्यसूत्रं कथं साहाय्यं करोति इति स्पष्टो भवति। अस्य मन्त्रस्य अवबोधने असमर्थत्वात् राथमहोदयाः तैलस्य स्थाने तैलाय पाठं कृतवान्। कौशिकगृह्यसूत्रे लिखितमस्ति, वीरिणतूलमिश्रम् इंगिडं प्रपुटे जुहोमि। अस्य प्रसंगस्य दर्शने तौलस्य सिद्धिर्भवति। यावदस्य प्रसंगस्य दर्शनं न भवति तावद् भ्रमः भविष्यत्येव। वैदिक वाङ्मयस्य ग्रन्थस्य कल्पसूत्रे प्रतिपादितम् अस्ति। कौशिकगृह्यसूत्रे नवीनाः शब्दाः दृश्यन्ते। यथा आखुकिरी मूषकानाम् उत्कीर्णमृत्तिकानां समूहः, अन्तलोमिः यस्य लोमानि अन्ते भवन्ति, प्रास् वाक्कलहः, प्रतिप्रास् प्रतिवादी, शकधूम ऋतुज्ञः, ज्योतिषी, अपचित गण्डमाला, तजद्भङ्ग एरण्डः, शिलाञ्जलाः, शस्यमञ्जरी, इशिकाञ्जी, नडयुवधारियुक्तः, जिम्कसः, यावकस्य पिष्टकं, स्रक्त्य एको वृक्षः इत्यादयः नवीनाः शब्दाः प्राप्यन्ते। कौशिकसूत्रस्य रचनाकालः। ब्लूमफील्ड महोदयानां मतम् अस्ति, कौशिकगृह्यसूत्रस्य रचना विषये यास्कतः पूर्वकालिकी रचना कौशिकगृह्यसूत्रस्य अस्ति। पाणिनितः यास्कः प्राचीनो अस्ति।
औफ्रेक्थ महोदयानां मतम् अस्ति गोपथ ब्राह्मणं यास्कतः प्राचीनम् अस्ति। पाणिनि द्वारा कौशिक गृह्य सूत्रस्य उल्लेखः प्राप्यते। कैलेंड महोदयस्य अनुसारेण गोपथ ब्राह्मणं कौशिक गृह्य सूत्रतः प्राचीनं विद्यते। डॉक्टर गास्ट्रा महोदयस्य अनुसारेण वैतान सूत्रं गोपथ ब्राह्मणतः प्राचीनम् अस्ति। अतः रचनाकालस्य निर्धारणे परस्परं वैमत्यं दृश्यते, परञ्च कौशिक गृह्य सूत्रकालः 50+ ख्रीष्टाब्दे पूर्वे निर्धारितम् अस्ति। अयं कालः यास्कतः अपि प्राचीनम् अस्ति। भाष्यकाराः अस्य गृह्यसूत्रस्य भाष्यकाराणां विषये विशदं विवेचनं न प्राप्यते, परञ्च केचन भाष्यकाराः अत्र लिखिताः सन्ति। तेषां संक्षिप्ततया परिचयः दीयते। दारिलः 41 खण्डिका युक्तम् अस्य गृह्यसूत्रस्योपरि दारिलकृत भाष्यम् 48 खण्डिका उपरि उपलब्धम् अस्ति। ब्लूमफील्ड महोदयस्य मतमस्ति दारिल भाष्यं सम्पूर्ण सूत्रोपरि अस्ति। अनेन भाष्येन केशवः परिचितोऽस्ति, परञ्च केशवस्य संकेते एवं न प्रतिभाति। दारिल भाष्यं स्पष्टं भाष्यम् अस्ति। कुत्रचित् प्रश्नोत्तर शैल्या अपि भाष्यं प्राप्यते। स्वकीये भाष्ये पाणिनि, जैमिनि प्रभृति आचार्याणां वर्णनं कुर्वन्ति एते। अस्मिन् भाष्ये केवलं शब्दार्थाः न सन्त्यपितु कर्मकाण्डीय क्लिष्टतानाम् अपि शमनं क्रियते। न केवलम् एवमेव अपितु तस्य महत्त्वानामुपर्यपि विवेचनम् अस्ति। दारिल महोदयानां विषये अधिकं वर्णनं न प्राप्यते, परन्तु उपाध्याय वत्स शर्मणः प्रपौत्राः आसन् एते दारिल महोदयाः। अस्योपाध्याय महोदयस्य चरणेषु एव अध्ययनम् अकरोत्। केशवः अस्य महोदयस्य भाष्यस्य नाम केशवी पद्धतिः अस्ति। ब्लूमफील्ड महोदयेन इयं पद्धति अपूर्णा प्राप्ता। 62 वर्षे श्री एच.आर. दिवेकर महोदयेन पूर्णरूपेण इयं पद्धति प्राप्तम्। अस्य अनुसारेण केशवस्य परिचयः इत्थं प्राप्यते। कौशिको वत्स शर्मा च तत्प्रपौत्रश्च दारिलः। शास्त्रविज्ञाने येषां हि चतुर्थो नोपपद्यते। अनेन श्लोकेन एवं प्रतिभाति दारिल महोदयस्य प्रति केशवस्याधिकं सम्मानम् आसीत्। केशव पद्धतिः वैशिष्ट्यपूर्ण पद्धतिरस्ति। अस्मिन् पद्धतौ नैकानाम् आचार्याणां नामानि उद्धृतानि सन्ति, यथा उपवर्षः, मनुः, गोभिलः, माहकिः, वंशब्राह्मणं, चारणविद्यानुयायिनः, दारिलः, रुद्रः, भद्रः, पैठिनसी इत्यादयः। अत्र गोभिले इत्यादयः सामवेदस्य गृह्यसूत्रकाराः सन्ति। सामवेदस्य एकस्य गृह्यसूत्रस्य नाम गोभिल गृह्यसूत्रम् अस्ति। तत्र अन्यान्यपि गृह्यसूत्राणि सन्ति, यथा खादिरादयः, परञ्च अत्र
खादिरस्य ब्राह्मणस्य विषये न प्राप्यते। अनेन प्रकारेण वंशब्राह्मणं सामवेदस्य एकं ब्राह्मणम् अस्ति। अष्टौ हि ब्राह्मणग्रन्थाः प्रौढं ब्राह्मणमादिमम् इति अष्टौ सामवेदस्य ब्राह्मणग्रन्थाः सन्ति। येषु अष्टसु एकं वंशब्राह्मणं विद्यते। अस्मिन् दारिलः, रुद्रः, भद्रश्च एते कौशिकगृह्यसूत्रस्य भाष्यकाराः सन्ति। एतेषां विषये अन्यानि स्रोतांसि नास्ति, अतः विशिष्टवर्णनं न भवितुं शक्नोति। एतद् अतिरिक्तं केशवी पद्धत्योपर्याधारिता अथर्वणीया पद्धतिः प्राप्यते, परञ्चास्य विषये विपुलं साहित्यं न प्राप्यते। अनेन प्रकारेण अथर्ववेदस्य कल्पसूत्राणां विषये ज्ञानं सर्वेषां कृते आवश्यकमस्ति। अथर्ववेदीयानां कृत्यानां तथा च अथर्ववेदीयानां जनानां कृते अथर्ववेदस्य कल्पसूत्राणाम् अध्ययनम् अतीव महत्वपूर्णम् अस्ति। अनेन अध्ययनेन कथम् अथर्ववेदीयानां जनानां संस्काराः तेन वेदेन माध्यमेन क्रियन्ते, तथा च तस्य के नियमाः सन्ति सम्पादनार्थम् एतत् सर्वं विज्ञायते। अतः अथर्ववेदीय कल्पसूत्राणां विषये अत्र वर्णनं कृत्वा अहम् अस्य विषयस्य संक्षेपं करोमि। अत्र विरामः क्रियते। मन्ये सर्वेषां कृते इदं व्याख्यानं लाभयुक्तं भवेत् स्यात् इति। धन्यवादः।